श्री सद्गुरु सायिना आनन्दे आनन्दिकूजिन भवेवायिनेन नमः त्वमेव माता पिता त्वमेव त्वमेव सखा त्वमेव त्वमेव विद्या द्रविणत्वमेव त्वमेव त्वमेव सर्वं मम देवदेव अयन वाचा चामसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृतित्व करोमि यद्यत् सकलं परस्मै नारायणायति समर्पयामि अच्युतं केशवं रामनारायणं श्रीरामोदरं वासुदेवं हरि दरम माधव कृपिक वल्ल जानकी नायक हरे राम हरे राम आरे राम राम हरे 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 कृष्ण हरे कृष्ण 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 हरे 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 गुरुदेव वत्त अनंता कसे स्तवावे अनंता कसेरे anta muka i'm gonna i सदा सस्वरूपं चिदानन्दकन्दं जगत्सम्भवस्थान संहारहेतुं स्वभक्ते चयामानुषं दर्शयन्तं नमामेश्वरं सद्गुरुं साहिनाथं भवद्वां तविद्वांसमार्ताण्डमिड्यं मनोवागते तं मुनिर्ध्यानगम्यं जगद्व्यापकं निर्मलं मामेश्वरं सद्गुरुं सायिनाथं भवाम्भोदिमग्नार्दितानां जनानां स्वपादाश्रितानां स्वभक्तिप्रियाणां समुद्धारणार्थं कलसं भवन्तं नमामेश्वरं सद्गुरुं सायिनाथं सदानीम् बुद्ध्या सफर्यादि सेवां तृणां कुर्वतां मुक्तिमुक्ति प्रदन्तां नमामीश्वरं सद्गुरुं सायिनाथम् अनेका श्रुता Come on! कृपानिधे किल नृणां सर्वार्थसिद्धिप्रद युष्मत्पादरजप्रभावमतुलं धातापि वक्ता क्षमः सद्भक्त्या शरणं कृताञ्जलिपुट सम्प्रापितोऽस्मि प्रभो श्रीमत्साई परेश पादकमलान् ज्ञान्यच्छरण्यं मम प्रभुम् माययोपहत चित्तशुद्धये चिन्तयाम्यमर्निशं मुदा शरत्सुधांशो प्रतिमं प्रकाशं कृपात पत्रं तव सायिनाथ त्वदीयपादाब्जसमाश्रितानां स्वच्छायया तापमपाकरोतु उपासनादैवत सायिनाथ स्तवैर्मयोपासनि नास्तु तस्त्वम् क्रमेण्मनोन्मे तव पादयुग्मे भृङ्गो यथाब्जे मकरन्दलुब्धः अनेकजल्मार्जितपापसंशयो भवेद्भवत्पादसरोज दर्शनात् क्षमस्व सर्वान्द परान्दपुञ्जकान् प्रसीद साये दयानिधे श्री साईनाथचरणामृतपोतचित्तास्सत्पादसेवनरतः सततं च भक्त्या संसारजन्योर्धवनिर्गतास्ते कैवल्यधामपरमं समवाप्नुवन्ते स्तोत्रमेतत्पठेद्भक्त्या यो नरस्तन्मना सदा सद्गुरो साईनाथस्य कृपापात्रं भवे ध्रुवं रुसो मम प्रियाम्बिका त्मजाहि रुषो रुषो भगिनी बन्धुहि श्वशुरसा सुबाई रुसो दद गुरु साई मा मरी कथि रुसो उसो नसुन पुसो न सुन बाइ त्या मजन भ्रातृजाया पुसो सो न प्रियसो ये प्रियसगे न ज्ञाते पुसो पुसो सुहृदना सखा स्वजननाप्तबन्धुपुषो पुसो न गुरुसहि वरि के रुसो पुसो न अबला ोरसा निपुष पुषो, पुषो न च भले सुजन साधु हीना पुसो वरे न गुरुषायि मामज रुसो रुसो रुषो रुषो चतुरतत्त्वविद् रुसो रुसो हि विदुस्नी श्री कुशल पण्डिता हे महिपते यति भज कापसे हे रुसो न दुरुषायि मा कधे ऋषो रुसो कवि ऋषे मुनि अनघषे धयोगे रुसो रुसो हि गृह देव

Gala. Uh -huh. धसो अशिव भाव मागे खसो प्रपञ्च मन हेरु यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्न ते हनाकं महिमान् सजन्त यत्र पूर्वे साध्या सन्ति देवाः ॐ राजाधिराजाय प्रसय साहिने नमो वयं वये श्रवणाय कुर्महे समे कामान् कामकामाय मह्यम् कामेश्वरो वै श्रवणो दधातु कुबेराय वै श्रवणाय महाराजाय नमः स्वस्ते सां भोज्यं स्वाराज्यं वैराज्यं पारमेष्ठं राज्यं महाराज्यमाधिपत्यमयं समन्तपर्या धीशात् सार्वभौमः शान्तादा परार्धात् पृथिव्यै समुद्रपर्यन्तायात् हे कराळिति तदप्येष श्लोकोऽभिगीतो मरुतः परिवेष्टारो मरुतस्यावसङ्ग्रहे आवीक्षितस्य कामप्रियेर्विश्वे देवा सभा श्रीनारायण वासुदेवाय सच्चिदानन्द सद्गुरु साईनाथ महाराज की जय करचरणकृतं वा कायजं कर्मजं वा श्रवणनयनजं वा मानसं वा वापराधं विहितमविहितं वा सर्वमे सर्वमेतत्क्षमस्व जय जय करुणाब्धे श्री श्रीप्रभो सायिनाथ श्रीसच्चिदानन्द सद्गुरु सायिनाथमहाराज ROOOOOO no.